हरिः ओम्। संस्कृतानुरागिणः सहृदयाः भारतीयवैदिकपरम्परायाः संरक्षणार्थं संवर्धनार्थं अनुवर्तनार्थञ्च अत्र मया कश्चन चिक्रोडप्रयासः क्रियमाणः वर्तते। जनेषु विद्यमानस्य विज्ञानस्य अर्थात् विशिष्टज्ञानस्य प्रकाशनार्थं प्रदीपनार्थं वा प्रश्नाः सन्ति। अत्र एतस्य विप्रप्रश्नाः इति संक्षिप्तनाम दत्तं मया। अत्र 20 प्रश्नाः सन्ति। प्रत्येकं प्रश्नस्य उत्तरं चिन्तयितुं 20 क्षणात्मकः 20 सेकेण्ड्स् कालः वर्तते। साहाय्यार्थं अ इ उ ऋ इति 4 विकल्पाः अपि भवन्ति। यदा प्रश्नाः आगच्छन्ति तदा विकल्पाः अपि आगच्छन्ति। भवन्तः समीचीनं विकल्पं चित्वा एकस्मिन् पत्रे पुस्तके वा लिखन्तु। अनन्तरम् उत्तरमपि परिशीलयन्तु। अन्ते युष्माभिः कति साधूत्तराणि दत्तानि इति प्रतिस्पन्दमञ्जूषायाम् अवश्यं लिखन्तु। कुतो विलम्बः? शुभमस्तु। आरम्भं कुर्मः। अत्र 20 प्रश्नाः सन्ति। प्रत्येकं प्रश्नस्य उत्तरचिन्तनार्थं 20 क्षणात्मकः कालः भवति। 4 विकल्पाः अपि अत्र सन्ति। सिद्धाः भवन्तु। अत्र आगतः अस्ति प्रथमः प्रश्नः। कृष्णद्वैपायनः इति प्रसिद्धः कः? अत्र सन्ति 4 विकल्पाः। अ वासुदेवः, इ वाल्मीकिः, उ वेदव्यासः, ऋ विश्वामित्रः। कृष्णद्वैपायनः इति प्रसिद्धः आसीत् कः? उत्तरं शीघ्रं चिन्तयन्तु। एकस्मिन् पुस्तके पत्रे वा लिखित्वा सिद्धाः भवन्तु। समयः अतीतः अस्ति। चिन्तनसमयः। पश्यामः इदानीम् उत्तरम्। साधु उत्तरम् अस्ति। उ वेदव्यासः कृष्णद्वैपायनः इति प्रसिद्धः आसीत् सः। द्वितीयः प्रश्नः अत्र अस्ति। सिद्धाः भवन्तु। सङ्गीतशास्त्रानुसारं कति स्वराः सन्ति? प्रश्नः अत्र अस्ति। चिन्तनसमयः आरब्धः। 4 विकल्पाः अपि आगताः। अ 7, इ 8, उ 9, ऋ 5। सङ्गीतशास्त्रानुसारं कति स्वराः सन्ति? चिन्तयन्तु। उत्तरं लिखित्वा सिद्धाः भवन्तु। चिन्तनसमयः अभवत्। इदानीं पश्यामः उत्तरम्। अत्र अस्ति उत्तरम् अ इति विकल्पः। साधु उत्तरमस्ति। सङ्गीतशास्त्रानुसारं 7 स्वराः भवन्ति। षड्ज मध्यम गान्धार ऋषभ दैवत इत्यादि 7 स्वराः सन्ति। तृतीयः प्रश्नः युष्माकं पुरतः अस्ति। प्राचेतसः इति कः प्रसिद्धः आसीत्? अत्र सन्ति विकल्पाः। चिन्तनसमयः आरब्धः। अ शुक्राचार्यः, इ वरुणः, उ वाल्मीकिः, ऋ व्यासः। प्राचेतसः इति कः प्रसिद्धः आसीत्? साधूत्तरं चित्वा लिखित्वा सिद्धाः भवन्तु। ओ समयः अभवत्। पश्यामः किमस्ति अत्र साधूत्तरमिति। विकल्पः उ वाल्मीकिः इति साधूत्तरमस्ति। प्राचेतसः इति तस्य नाम आसीत्। प्रचेताः इति ऋषिः आसीत्, तस्य पुत्रः, अतः प्राचेतसः इति तस्य नाम। चतुर्थं प्रश्नं पश्यामः। सिद्धाः भवन्तु। अत्र अस्ति मेलुकोटे इति क्षेत्रे चलुवनारायणस्वामी विग्रहस्य प्रतिष्ठापकः कः? मेलुकोटे इति क्षेत्रे चलुवनारायणस्वामी विग्रहस्य स्थापनं कृतवान् कः सः? चिन्तनसमयः आरब्धः। अत्र 4 विकल्पाः अपि आगताः। अ मध्वाचार्यः, इ शङ्कराचार्यः, उ सुरेश्वराचार्यः, ऋ रामानुजाचार्यः।
चलुवनारायणस्वामी विग्रहस्य स्थापकः कः? अस्तु, चिन्तनसमयः समाप्तः। उत्तरं पश्यामः। अत्र अस्ति रामानुजाचार्यः चलुवनारायणस्वामी विग्रहं मेलुकोटे इति क्षेत्रे प्रतिष्ठापितवान्। अस्तु, पञ्चमः प्रश्नः अत्र युष्माकं पुरतः। नाट्यराज्ञी इति प्रसिद्धा का? अत्र चत्वारः विकल्पाः सन्ति। पश्यन्तु, अवलोकयन्तु, चिन्तनं कुर्वन्तु। अ श्यामला, इ शान्तला, उ श्रीदेवी, ऋ शकुन्तला। नाट्यराज्ञी इति का प्रसिद्धा? शीघ्रं चिन्तयित्वा उत्तरं लिखन्तु। सिद्धाः भवन्तु। साधु उत्तरं पश्यामः। चिन्तनसमयः समाप्तः। इदानीं समीचीनम् उत्तरं पश्यामः। अत्र अस्ति उत्तरम् इ शान्तला। सा नाट्यराज्ञी इति प्रसिद्धा आसीत्। अस्तु, अग्रिमः षष्ठः प्रश्नः अत्र अस्ति। सर्पध्वजः इति कः प्रसिद्धः? अत्र चत्वारः विकल्पाः सन्ति। अ भीमः, इ कर्णः, उ अश्वत्थामा, ऋ दुर्योधनः। सर्पध्वजः इति प्रसिद्धः कः? शीघ्रं चिन्तयन्तु, उत्तरं लिखित्वा सिद्धाः भवन्तु। चिन्तनार्थं 20 क्षणात्मकः कालः आसीत्। सः कालः समाप्तः। अत्र इदानीम् उत्तरं पश्यामः। सम्यक् अस्ति उत्तरं। ऋ दुर्योधनः सर्पध्वजः इति प्रसिद्धः अस्ति। अस्तु, इदानीं सप्तमः प्रश्नः अत्र अस्ति। रावणः सीताम् अपहृत्य लङ्कायां कुत्र अस्थापयत्? चिन्तनसमयः आरब्धः। अ द्वैतवने, इ पाताले, उ अशोकवने, ऋ अन्तःपुरे। रावणः सीताम् अपहृत्य लङ्कायां कुत्र स्थापितवान्? शीघ्रं चिन्तनं कुर्वन्तु। भवन्तः जानन्ति उत्तरम्। उत्तरं लिखित्वा सिद्धाः सन्ति इति भावयामि। पश्यामः किमस्ति अत्र उत्तरम्। उ अशोकवने इति साधूत्तरमस्ति। रावणः सीताम् अपहृत्य अशोकवनम् इति स्थाने स्थापितवान्। अस्तु, अग्रिमः प्रश्नः अत्र अस्ति। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् इति प्रसिद्धं वाक्यं कस्मिन् ग्रन्थे अस्ति? चिन्तनसमयः आरब्धः। अ बुद्धचरिते, इ भगवद्गीतायां, उ रघुवंशे, ऋ रामायणे। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् इति प्रसिद्धं वाक्यमस्ति। प्रसिद्धा उक्तिः कस्मिन् ग्रन्थे अस्ति? समयः अतीतः अस्ति। उत्तरं पश्यामः। इ भगवद्गीतायाम् इति उत्तरं साधु भवति। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् इति श्रीकृष्णस्य वचनमिदं। प्रसिद्धा उक्तिः एषा अस्ति। अस्तु, इदानीं नवमं प्रश्नं वयम् अत्र पश्यामः। सुग्रीवस्य कपिसैन्यस्य वैद्यः कः? अत्र चिन्तनसमयः आरब्धः अस्ति। चत्वारः विकल्पाः अपि अत्र आगताः। अ सुश्रुतः, इ धन्वन्तरिः, उ सुषेणः, ऋ चरकः। सुग्रीवस्य कपिसैन्यस्य वैद्यः कः? समयः अतीतः भविष्यति। शीघ्रं चिन्तयित्वा सिद्धाः भवन्तु। समयः अभवत्। इदानीं पश्यामः किमस्ति उत्तरम्। अत्र अस्ति समीचीनम् उत्तरम्। उ सुषेणः आसीत् सुग्रीवस्य कपिसैन्यस्य वैद्यः सः सुषेणः। अस्तु, इदानीं दशमः प्रश्नः अत्र। तारकासुरस्य हन्ता देवः कः? चिन्तनं कुर्वन्तु। चत्वारः विकल्पाः सन्ति। साहाय्यं स्वीकुर्वन्तु। अ षण्मुखः, इ इन्द्रः, उ शिवः, ऋ विष्णुः। तारकासुरस्य हन्ता कः? सिद्धाः भवन्तु। चिन्तनकालः इदानीं समाप्तः अस्ति। समीचीनम् उत्तरं पश्यामः। अत्र भवति उत्तरं।
षण्मुखः अस्ति तारकासुरस्य हन्ता देवः कार्तिकेयः षडाननः इत्यादि नाम्ना प्रसिद्धः षण्मुखः। अस्तु, इदानीम् अग्रिमः प्रश्नः, अत्र 11 प्रश्नः। गायत्री मन्त्रे कति अक्षराणि सन्ति? अत्र चिन्तनसमयः आरब्धः। 4 विकल्पाः सन्ति। अ 22, इ 24, उ 26, ऋ 28। गायत्री मन्त्रे कति अक्षराणि सन्ति? प्रश्नः। उत्तरं चिन्तयन्तु, शीघ्रं लिखित्वा सिद्धाः भवन्तु। चिन्तनसमयः अतीतः अस्ति। इदानीं साधूत्तरं पश्यामः। अत्र अस्ति उत्तरम् इ 24। नाम गायत्री मन्त्रे 24 अक्षराणि सन्ति। अस्तु, इदानीं 12 प्रश्नः। अत्र अस्ति यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इति प्रसिद्धं वाक्यम् एतदस्ति। एतद् वाक्यं कस्मिन् ग्रन्थे अस्ति इति प्रश्नः। 4 विकल्पाः अत्र। अ रामायणे, इ महाभारते, उ मनुस्मृतौ, ऋ नीतिशतके। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इति वाक्यम् एतेषु 4 विकल्पेषु कस्मिन् ग्रन्थे अस्ति? अस्तु, इदानीं समयः आगतः। साधूत्तरं पश्यामः। मनुस्मृतिः इति स्मृतिग्रन्थः अस्ति। तस्मिन् ग्रन्थे मनुस्मृतौ यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इति मनुमहर्षिः उक्तवान् तद्वाक्यमस्ति। अभिनन्दनानि ये साधूत्तरं लिखितवन्तः, तेभ्यः सर्वेभ्यः अभिनन्दनानि। अस्तु, इदानीं 13 प्रश्नः। अत्र दुश्शला कस्य पुत्री आसीत्? चिन्तनसमयः आरब्धः। अ दुःशासनस्य, इ दशरथस्य, उ धृतराष्ट्रस्य, ऋ रावणस्य। दुश्शला कस्य पुत्री आसीत्? कस्य तनया दुश्शला? चिन्तनं कुर्वन्तु, उत्तरं लिखित्वा सिद्धाः भवन्तु। चिन्तनसमयः अभवत्। इदानीम् उत्तरं पश्यामः। अत्र अस्ति साधूत्तरम् उ धृतराष्ट्रस्य पुत्री आसीत् दुश्शला। अस्तु, अग्रिमः प्रश्नः आगच्छति। अत्रैव पश्यन्तु। प्रश्नः अत्र अस्ति गौतमबुद्धस्य आप्तः शिष्यः कः आसीत्? बहु सुलभः प्रश्नः, प्रसिद्धः अस्ति अयं विचारः। अत्र 4 विकल्पाः सन्ति। चयनं कुर्वन्तु। अ धर्मवीरः, इ आनन्दः, उ नन्दनः, ऋ अशोकः। गौतमबुद्धस्य आप्तः परमाप्तः आसीत् एषः शिष्यः कः? किं नाम तस्य? चिन्तनं कृतं युष्माभिः। इदानीं पश्यामः किम् अस्ति साधूत्तरम्। अत्र भवति इ आनन्दः इति गौतमबुद्धस्य परमाप्तः शिष्यः, तस्य नाम अस्ति एतत् आनन्दः इति। अस्तु, इदानीम् अग्रिमप्रश्नं पश्यामः। अत्र अस्ति गीतगोविन्दः इति कृतेः कर्ता कः? गीतगोविन्दः इति प्रसिद्धा कृतिः अस्ति। तस्याः कृतेः कर्ता कः? चिन्तनसमयः आरब्धः अस्ति। अ जयदेवः, इ कालिदासः, उ शङ्कराचार्यः, रे चाणक्यः इति 4 विकल्पाः सन्ति। चिन्तनं कृत्वा समीचीनं विकल्पं चित्वा सिद्धाः भवन्तु। चिन्तनकालः अभवत्। इदानीं किमस्ति अत्र समीचीनम् उत्तरम् इति पश्यामः। अत्र भवति अ जयदेवः इति साधूत्तरं गीतगोविन्दः इति प्रसिद्धायाः कृत्याः अथवा कृतेः कर्ता भवति जयदेवः। अस्तु, इदानीं 16 प्रश्नः अत्र वर्तते। भारविकवेः जन्मनाम किम् आसीत्? प्रसिद्धः कविः अस्ति भारविः, तस्य जन्मनाम किम् आसीत्? चिन्तयन्तु। अ जलोदरः, इ कालोदरः, उ लम्बोदरः, ऋ दामोदरः। भारविकवेः जन्मनाम किम् आसीत्? पित्रा कृतं नाम किम् आसीत्? चिन्तनं कृत्वा लिखित्वा सिद्धाः भवन्तु।
अत्र समयः अतीतः अस्ति। पश्यामः इदानीं किमस्ति साधूत्तरमिति। अत्र भवति ऋ दामोदरः इति भारविकवेः पित्रा कृतं नाम अस्ति। दामोदरः इति सः संस्कृतपञ्चमहाकाव्येषु अन्यतमस्य किरातार्जुनीयस्य कर्ता अस्ति भारविः। अस्तु, इदानीं 17 प्रश्नः अत्र अस्ति। ललितासहस्रनामस्तोत्रं भवन्तः श्रुतवन्तः। कस्मिन् पुराणे अस्ति तत् स्तोत्रम्? अत्र 4 विकल्पाः सन्ति। साधूत्तरं चिन्वन्तु। अ शिवपुराणे, इ ब्रह्माण्डपुराणे, उ नारदपुराणे, ऋ देवीपुराणे। किमस्ति अत्र साधूत्तरं? चिन्तयन्तु। ललितासहस्रनामस्तोत्रम्। चिन्तनसमयः अभवत्। इदानीम् उत्तरं पश्यामः। इ ब्रह्माण्डपुराणे इति साधूत्तरं भवति। ललितासहस्रनामस्तोत्रं यदस्ति तत् स्तोत्रं ब्रह्माण्डपुराणे अस्ति। अस्तु, इदानीम् अग्रिमप्रश्नम् अत्र पश्यामः। लोपामुद्रायाः पतिः महर्षिः कः? लोपामुद्रायाः पतिः। अस्तु, चिन्तनसमयः आरब्धः। 4 विकल्पाः आगताः। अ भृगुः, इ अगस्त्यः, उ मतङ्गः, ऋ भरद्वाजः। लोपामुद्रायाः पतिः कः? चिन्तनसमयः अतीतः। इदानीम् उत्तरं पश्यामः। इ अगस्त्यः भवति लोपामुद्रायाः पतिः। सः महान् ऋषिः आसीत् अगस्त्यः। अस्तु, इदानीं 19 प्रश्नः अत्र भवति। शुक्राचार्यस्य पिता कः इति प्रश्नः। चिन्तनकालः आरब्धः। 4 विकल्पाः आगताः। अ च्यवनः, इ भरद्वाजः, उ बृहस्पतिः, ऋ भृगुः। शुक्राचार्यस्य पिता कः इति प्रश्नः। चिन्तयित्वा उत्तरं लिखन्तु। सिद्धाः भवन्तु। चिन्तनसमयः अभवत्। इदानीं पश्यामः उत्तरम्। अत्र अस्ति ऋ भृगुः भवति शुक्राचार्यस्य पिता। अतः शुक्राचार्यस्य भार्गवः इत्यपि नाम वर्तते। इदानीम् अत्र आगतः भवति अन्तिमः प्रश्नः। पश्यन्तु। सौम्यः इति कस्य ग्रहस्य नाम अस्ति? सौम्यः इति नाम। अत्र 4 विकल्पाः भवन्ति। चिन्वन्तु। अ गुरुः, इ मङ्गलः, उ बुधः, ऋ चन्द्रः। सौम्यः इति कस्य ग्रहस्य नाम अस्ति? चिन्तनं कुर्वन्तु। चिन्तनकालः अतीतः अस्ति। इदानीं वयं पश्यामः किम् अस्ति साधूत्तरमिति। उ बुधः भवति सौम्यः। सौम्यः इति बुधग्रहस्य अपरं नाम अस्ति। अस्तु, अभिनन्दनानि ये सम्यक् उत्तरं लिखितवन्तः। कृपया पश्यन्तु। भवन्तः 20 अङ्कानाम् एतस्यां स्पर्धायां कति अङ्कान् प्राप्तवन्तः इति पश्यन्तु। सदापि स्मरन्तु, अस्माकं मन्त्रः अस्ति वदामि संस्कृतं, नमामि भारतम्। धन्यवादः। पुनः मिलामः।